આપણે નારાયણ નિષદ પારાયણ કરીશું। જેને પણ નારાયણ નિષદ પારાયણ કરવું હોય તે ચોરીની આસપાસ ઊભા રહી જશે। નવદંપતિને આશીર્વાદ આપવા માટે ભગવાન વિષ્ણુના નારાયણ નિષદ પારાયણ કરીશું। हरि ओम सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभुवं विश्वं नारायणं देवं अक्षरं परमं पदं विश्वतः परमानित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषः सद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परो ज्योतिः आत्मा नारायण पर नारायण परं ब्रह्म तत्त्वं नारायण पर नारायण परो ध्याता ध्यानं नारायण पर यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अंतर्बहिश्च तत्सर्व व्याप्य नारायण स्थितः अनन्तम् अव्ययं कविं समुद्रेरितं विश्वशंभुवं पद्मकोशं प्रतीकाशं हृदयं चाप्यतो मुखम् अगो निश्चावितस्त्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालातुलं भाति विश्वस्यायतनं महत् सन्ततं शिलाभिस्तु लम्बत्याघोषसन्निभं तस्यान्ते सुशिरं सूक्ष्मं तस्मिन् सर्वप्रतिष्ठितम् तस्य मध्ये महान् अग्निः विश्वार्ची विश्वतो मुखः सोग्रभुग्वी भजन्ति तिष्ठन् आहारमजरन्तवी तीर्यगुर्ध्वपदशायी रस्मयस्तस्य सन्तता।